नमस्कारः। सर्वेषां स्वागतम् अभिनन्दनम्। महाभारतस्य शान्तिपर्वणः तृतीये भागे इदानीं ये अस्माकं पठनीयाः विषयाः सन्ति ततः पूर्वं वयम् अस्माभिः गतभागे यत् पठितं तस्मिन् विषये ज्ञास्यामः। तत्र युधिष्ठिरस्य शोकम् अपाकर्तुं अर्जुनादयः श्रीकृष्णादयः द्वैपायनादयः महान्तं प्रयत्नं कुर्वन्ति। तत्र विविधदृष्टान्तानां माध्यमेन ते युधिष्ठिरं प्रबोधयन्ति। तत्र युधिष्ठिरः अन्ते अङ्गीकरोति। इदानीं सः पृच्छति किं करणीयं किं न करणीयम् इति। अत्र पठनीयविषयेषु कर्मादिवर्णनं, तत्पश्चात् कर्तव्यादीनां वर्णनं, धर्मविचारः, राजधर्मः, युधिष्ठिरस्य राजधानीं प्रति गमनं, तदनन्तरं ज्येष्ठानां सम्मानः, कार्यविभाजनञ्च, पुनः श्राद्धवर्णनं, शरशय्यावर्णनं, भीष्मोपदेशः, राज्ञः कर्तव्यं, नृपतिवैशिष्ट्यम् इति एते विषयाः सन्ति येषाम् इदानीं वयं चर्चां करिष्यामः। पूर्वभागे भवद्भिः पठितमेव यत् अर्जुन वेदव्यास श्रीकृष्णादीनां बहूनामपि बोधनेन युधिष्ठिरः मोहितः आसीत्, शोकाकुलश्च आसीत्। इदानीं सः वदति यत् मया कथं मुक्तिः प्राप्यते। कानि कृत्वेह कर्माणि प्रायश्चित्तीयते नरः, किं कृत्वा चैव मुच्येत तन्मे ब्रूहि पितामह। सः भीष्मपितामहं पृच्छति, हे पितामह, कानि कर्माणि कृत्वा अहं प्रायश्चित्तं कर्तुं शक्नोमि येन पापात् विमुक्तश्च भविष्यामि इति प्रश्नः। तत्र उत्तरति व्यासः, अकुर्वन् विहितं कर्म प्रतिषिद्धानि चाचरन् प्रायश्चित्तीयते ह्येवं नरो मिथ्या च वर्तयन्। अकुर्वन् विहितं कर्म, सः वदति यत् कर्म विहितम् अस्ति तं यः न करोति, अप्रतिषिद्धानि चाचरन्, यत् कर्म प्रतिषिद्धम् अस्ति निषिद्धम् अस्ति, यस्य निषेधः वर्णितः तं यः आचरति, प्रायश्चित्तीयते ह्येवम्, एवं प्रकारेण सः प्रायश्चित्तं कर्तुं शक्नोति। नरो मिथ्या च वर्तयन्, यदि मिथ्याचारः कुत्रापि सञ्जातः तस्यापि प्रायश्चित्त विधानम् अस्ति, सः प्रायश्चित्तं कर्तुम् अर्हति। प्रायश्चित्तः कैः जनैः करणीयः इत्यस्मिन् विषये विस्तरेण वदन्ति। यश्चाग्निनपविध्येत तथैव ब्रह्मविक्रयी, एतान्येतांसि सर्वाणि व्युत्क्रान्तसमयश्च यः। अत्र पुनः कैः प्रायश्चित्तः करणीयः इत्यत्र प्रश्ने कृते सति उत्तरन्ति, यश्च अग्नीन् अपविध्येत, यः अग्नीनाम् अपमाननं करोति, अपविध्यति, अथ च ब्रह्मविक्रयी, ब्रह्मविक्रयी इत्युक्ते यः विद्यायाः ज्ञानस्य व्यापारं करोति, बहु धनं स्वीकृत्य ज्ञानं ददाति, अथ च यस्य कार्यस्य कृते नियुक्तः तत् कार्यं सम्यक् रूपेण न सञ्चालयति। अस्मिन् विषये तत्र मालविकाग्निमित्रं नामके नाटके महाकविना कालिदासेन अपि उक्तमस्ति, यस्यागमः केवल जीविकायै तं जानपण्यं वणिजं वदन्ति। एवं प्रकारेण यः केवलम् आजीविकायै ज्ञानस्य आदानप्रदानं करोति सः ज्ञान विक्रेता व्यापारी एव अस्ति इति कालिदासस्य अभिमतम्। अत्र भगवान् वेदव्यासोऽपि तथैव कथयति, यः ब्रह्मविक्रयी अस्ति, ज्ञानस्य विक्रयणं करोति, आदानप्रदानं करोति, व्यापारं करोति, वाणिज्यं करोति, सः पापी अस्ति, पापीयान् अस्ति, पापभाक् अस्ति, सः तस्य प्रायश्चित्तं कुर्यात्। एतत् व्युत्क्रान्तसमयस्य यत् कार्याणि सर्वाणि सर्वेषां कृते समयः निश्चितः अस्ति, समयेन सर्वाणि कार्याणि साधनीयानि, यत् तथा न जातं तर्हि सः तस्य प्रायश्चित्तं कुर्यात् इति कथनस्य अभिप्रायः।
पुनः कर्तव्यादीनां वर्णनं किं करणीयं किं न करणीयम् एवमेव 37 च अध्याये कर्तव्यादीनां वर्णनं तत्र विस्तरेण कृतमस्ति। भक्ष्याभक्ष्येषु सर्वेषु वाच्यावाच्ये तथैव च अज्ञानज्ञानयो राजन् विहितान्यनुजानते। अत्र कथयति किं भक्षणीयं किं न भक्षणीयम्, एतेषु सर्वेषु किं वक्तव्यं किं च न वक्तव्यं। तथैव तत्रापि अज्ञानं ज्ञानं च, अज्ञान ज्ञानयोर्मध्ये कः भेदः इत्यत्र विहितानि अनुजानते। राजन् यः जानाति विहितानि यः जानते, अजानता तु कृतं पापं गुरु सर्वं भवत्युत। यदि कश्चित् किमपि पापं ज्ञात्वा करोति, अहम् इतः गच्छन् अस्मि, मम पादयोः अधः कश्चित् प्राणी आगतः, मया सः दृष्टः, ज्ञात्वापि पादेन तस्य मर्दनं क्रियते चेत् सः महत् पापं भवति, तस्य महत् पापं। किन्तु अज्ञानेन यदि क्रियते चेत् तत्र तद् पापं न इति। जानता तु कृतं पापं गुरु अर्थात् महत् भारयुक्तम्। अज्ञानात् स्खलिते दोषे प्रायश्चित्तं विधीयते। यदि ज्ञात्वा कोऽपि पापं करोति तस्य कृते प्रायश्चित्तस्य प्रावधानं नास्ति। अज्ञानात् स्खलनवशात् गच्छतः स्खलनं क्वापि भवत्येव प्रमादतः इति वदन्ति बुधाः। तत्र अज्ञानवशात् अज्ञानता कारणात् यदि दोषः जातः पापं भवति, तस्य प्रायश्चित्तस्य विधानं वर्णितम् अस्ति इति कथनस्य अभिप्रायः। अत्र पुनः भक्ष्याभक्ष्यं वदन्ति। अपरस्मिन् अपि अध्याये युधिष्ठिरः व्यासमेव पृच्छति। एवमुक्तो भगवता धर्मराजो युधिष्ठिरः चिन्तयित्वा मुहूर्तं तु प्रत्युवाच तपोधनं। पुनः धर्मराजो युधिष्ठिरः एवमुक्तः, भगवता व्यासेन धर्मराजः उक्तः किं चिन्तयित्वा मुहूर्तं तु प्रत्युवाच तपोधनं। सः किञ्चित् चिन्तयति, पश्चात् तं वदति किं भक्ष्यं किम् अभक्ष्यं च किं च देयं प्रशस्यते किं च पात्रमपात्रं वा तन्मे ब्रूहि पितामह। हे पितामह, हे वेदव्यास मुने, किं भक्ष्यं किं च अभक्ष्यं किं च देयं प्रशस्यते, कस्य दानं करणीयं, किं च पात्रं स्यात् किं च अपात्रं स्यात्, तत् सर्वमपि करणीयम् अकरणीयं पात्रम् अपात्रं भवान् मां वदतु, मां बोधयतु, अहं तस्मिन् विषये न जानामि इति कथनस्य अभिप्रायः युधिष्ठिरस्य। तदनन्तरं व्यासः तत्र वदति भक्ष्याभक्ष्यनिरूपणं। सक्तुधाना करम्भाश्च नोपभोज्याश्चिरस्थिताः। सक्तु तत्र सत्तु इति तत्र लोकभाषायाम् उच्यते। गोधूमस्य चूर्णनिर्मिताः तण्डुलनिर्मिताः ये पदार्थाः सन्ति, भोज्यवस्तूनि सन्ति, बहुकालपूर्वं यानि पक्वानि सन्ति निर्मितानि सन्ति, तेषां 6 होरानन्तरं 7 होरानन्तरं वा भक्षणं न करणीयम् इति एवं प्रकारेण अत्र वर्णितम्। देवान् पितॄन् मनुष्याश्च मुनीन् गृह्याश्च देवताः पूजयित्वा ततः पश्चात् गृहस्थो भोक्तुमर्हति। गृहस्थधर्मे ये जनाः निवसन्ति ते कदा भोजनं कुर्युः, कदा भोजनं कर्तुं शक्नुः, तद् स्पष्टरूपेण वदति। देवान् देवेभ्यः भोगोपभोगं दत्त्वा पितॄन् पितृभ्यः समर्प्य तेषां भागं, मनुष्याश्च मुनीन् गृह्याश्च देवता, मनुष्यान् अन्ये ये लघु बालक बालिकाः सन्ति वृद्धाः सन्ति तान् पूर्वं दद्यात्। पश्चात् कश्चित् ऋषिः मुनिः साधुः भिक्षुः वा द्वारे समागतः चेत् तस्मै भोजनं दातव्यं। तत्पश्चात् गृह्याश्च देवताः अर्थात् अतिथयः ये सन्ति तान् भोजनं दद्यात्। पूजयित्वा ततः पश्चात् गृहस्थो भोक्तुमर्हति। गृह्याश्च देवताः पूजयित्वा अतिथिदेवान् पूजयित्वा सर्वान् भोजनं प्रदाय सर्वेषां व्यवस्थां कृत्वा पश्चात् यः गृहस्थाश्रमी अस्ति सः भोजनं कर्तुम् अर्हति इति अत्र भगवता वेदव्यासेन वर्णितमस्ति। धर्मस्य विचारः। धर्मविषये यद्यपि धर्मो रक्षति रक्षितः इति महाभारतस्य एव कथनमिदम्, अग्रे पुनः वेदज्ञानं ब्राह्मणानां कृते अनिवार्यम् इति वर्णयति तत्र भगवान् वेदव्यासः। यथा दारुमयो हस्ति यथा चर्ममयो मृगः ब्राह्मणश्चानधीयानस्त्रयस्ते नामधारकाः। सम्यक् रीत्या अत्र ब्राह्मणैः किं करणीयं, क्षत्रियैश्च किं करणीयम् इति वदति। दारुमयः काष्ठनिर्मितः गजः
अथ च चर्म निर्मितः मृगः हरिणः ब्राह्मणश्च यः वेदं न जानाति अज्ञानी ब्राह्मणः एते त्रयः अपि केवलं नामधारकाः नाममात्रस्य कृते एषः ब्राह्मणः एषः अस्ति अथ च सः मृगः इति वक्तुं शक्यते अन्यत् एतेषां किमपि नास्ति। कथनस्य अभिप्रायः ब्राह्मणेन निष्कारणो षडङ्गो वेदोऽध्येयो ज्ञेयश्च इति या सूक्तिः सा कार्यकरणीया निरन्तरं वेदानां धर्मशास्त्राणाम् अध्ययनं करणीयम्। अग्रे पुनः धर्मलक्षणं वदति अदत्तस्यानुपादानं दानमध्ययनं तपः अहिंसा सत्यमक्रोधः क्षमेज्या धर्मलक्षणम्। अत्र अदत्तस्य अनुपादानं यः कश्चित् कोऽपि ददाति तद् गृहीतव्यं स्वीकर्तव्यं, यद् दत्तं नास्ति तद् तस्य अग्रहणं न ग्रहणम्। अनन्तरं दानम् अध्ययनं तपः अहिंसा पुनः सत्यभाषणं सत्यम् अक्रोधः क्षमा ईज्या पूजा अर्चना इत्यादि एतद् धर्मस्य लक्षणम् इति कथनस्य अभिप्रायः। यदि कोऽपि किमपि वस्तु ददाति तदेव तत् स्वीकरणीयम्, अर्थात् अदत्तस्य अनुपादानम् अदत्तस्य आदानं क्रियते चेत् तद् अधर्मम् अधार्मिकं कार्यं तद् न करणीयं कदापि। दानं सदैव करणीयम् अध्ययनादिकं तु तत्र मनुनापि धर्मस्य दशकं धर्म धृतिक्षमा दमोस्तेयं शौचमिन्द्रिय निग्रह धीरविद्या सत्यमक्रोधः दशकं धर्मलक्षणम्। एवं प्रकारेण धर्मस्य 10 लक्षणानि तत्र उक्तानि सन्ति। अत्र एतानि लक्षणानि उक्तानि। पुनः सामान्यधर्मान् अतिरिच्य राज्ञः कः धर्मः स्यात् राजा किं कुर्यात् युधिष्ठिर उवाच तत् युधिष्ठिरः वदति श्रोतुमिच्छामि भगवन् विस्तरेण महामुने राजधर्मान् द्विजश्रेष्ठ चातुर्वर्ण्यस्य चाखिलान्। हे महामुने विस्तरेण सविस्तरम् अहं श्रोतुमिच्छामि राजधर्मस्य ये धर्मः सन्ति राज्ञां चातुर्वर्ण्यस्य ब्राह्मण क्षत्रिय शूद्र वैश्य एतेषां चतुर्णां वर्णानां ये खलु धर्मः सन्ति तान् अहं श्रोतुम् इच्छामि तद्वदतु। तदा व्यासः उत्तरति प्रहि भीष्मं महाबाहो वृद्धं कुरु पितामहं सते वक्ष्यति धर्मज्ञः सूक्ष्मधर्मार्थतत्त्ववित्। यदा युधिष्ठिरः एतद् पृच्छति व्यासं तदा व्यासः वदति भवान् भीष्मस्य पार्श्वे गच्छतु। सः भीष्मः एव भीष्मपितामहः एव सूक्ष्मधर्मार्थतत्त्ववित् सूक्ष्मधर्मार्थतत्त्वं जानाति सः धर्मज्ञः अस्ति सः एव भवन्तं बोधयिष्यति इति। तमभ्येहि पुरा प्राणान् स विमुञ्चति धर्मवित् किन्तु सः इदानीं सरशय्यायाम् अस्ति भवता त्वरा विधेया शीघ्रं तत्र गन्तव्यम् अन्यथा सः प्राणान् त्यक्षति तस्य प्राणवियोगः भवितुम् अर्हति अतः शीघ्रमेव तत्र गच्छतु इति कथनस्य अभिप्रायः। युधिष्ठिरः ततः पूर्वं स्वराजधानीं हस्तिनापुरं गच्छति। साक्षात् भगवता श्रीकृष्णेन वेदव्यासेन देवस्थानेन अर्जुनेन च प्रबोधितः युधिष्ठिरः मानसिकं दुःखं परित्यज्य धृतराष्ट्रं पुरस्कृत्य राजधानीं हस्तिनापुरं प्रविशति। तेन सह भीमः अर्जुनः युधिष्ठिरः नकुलसहदेवादयः सर्वेपि पंच पांडवाः सन्ति। ते पंच रथमारुह्य भ्रातरः समलंकृताः भूतानीव समस्तानि राजन् ददृशिरे तदा। तो तदा भगवान वेदव्यासः कथयति एते पंच भ्रातरः रथस्य उपरि तथा प्रतीयन्ते यथा पंच महाभूतानि यथा भवन्ति। पृथ्वी जल तेज वायु आकाशादयः पंच महाभूतानि तद्वद एव एते भीम अर्जुन युधिष्ठिरादयः शोभन्ते। निखिलमपि नगरं राजमार्गाः सुसज्जिताः तेषां कृते 39 अध्यायेपि राजभवनस्यैव वर्णनं वर्तते। तत्र राजभवनं कथं सुसज्जितं राजमार्गाः सुसज्जिता तेषां स्वागताय ते तत्र हस्तिनापुरं स्वराजधानीं प्राप्नुवन्ति। तत्र गत्वा युधिष्ठिरः घोषणां करोति ज्येष्ठानां सम्मानः कार्यस्य विभाजनं च अत्र वर्णितमस्ति। युधिष्ठिरः धृतराष्ट्रस्य बहु सम्मानं करोति तत्र वदति च सर्वान्
धृतराष्ट्रो महाराजः पिता नो देवतं परम् अस्य शुश्रूषणं कार्यं मया नित्यमतनृणा। सः वदति एषः धृतराष्ट्रः महाराजा अस्ति, अस्माकं सर्वेषां ज्येष्ठः श्रेष्ठः पिता, दैवतम् अस्माकं कृते एषः देवतुल्यः सम्माननीयः। अस्य अस्माभिः सेवा शुश्रूषा करणीया नित्यं सर्वैः, मया अपि नित्यम् अतनृणा। तत्र आलस्यं परित्यज्य एतेषां धृतराष्ट्रमहाभागानां सेवा करणीया इति भावः। तस्य धृतराष्ट्रं प्रति अयं विनीतभावः अत्र प्रदर्श्यते अस्माभिः। युधिष्ठिरस्य ज्येष्ठानां सम्मानस्य कार्यविभाजनस्य अग्रे पुनः वर्णनं। यौवराज्ये भीमसेनः तत्र सर्वेषां कृते कार्यस्य विभाजनं करोति योग्यतानुसारं। यौवराज्ये युवराजपदे भीमसेनस्य नियुक्तिः। मन्त्रे निश्चये चैव विदुरम् अयोजयत् युधिष्ठिरः। कृताकृतपरिज्ञाने किं करणीयं किं न करणीयं, कः किं कुर्यात् कः किं न कुर्यात् इति, तथा च आयव्ययचिन्तने कति रूप्यकाणाम् आयः कति रूप्यकाणां व्ययः राजकार्ये भवति, तत्र तस्मिन् सन्दर्भे सञ्जयं च योजयामास युधिष्ठिरः। बलस्य परिमाणे च भक्तवेतनयोस्तथा नकुलं व्याधिसद्राजा कर्मिणामन्वेक्षणे। अनन्तरं नकुलं बलस्य परिमाणे अस्माकं सेनायां कति जनाः सन्ति, कति इतोपि अपेक्षिताः सन्ति तस्य परिमाणं, पुनश्च भक्तवेतनयोस्तथा सर्वेभ्यः सैनिकेभ्यः राजमन्त्रिभ्यः अन्येभ्यः कर्मकरेभ्यः च समयेन वेतनं दीयते न वा, तेषां भोजनादि व्यवस्था क्रियते न वा, तत्सर्वं द्रष्टुं नकुलम् आदिशत् युधिष्ठिरः राजा। कर्मिणाम् अन्वेक्षणे ये कर्मकराः सन्ति कर्मचारिणः तेषाम् अन्वेक्षणे दर्शनार्थं तेषां कार्यस्य दर्शनार्थं समयेन कार्यं क्रियते न वा, एतत् सर्वम् अवलोकयितुं नकुलः। शत्रूणाम् उपरि आक्रमणस्य दायित्वम् अर्जुनाय दत्त्वा सहदेवं तु निजं समीपस्थं नियोजितवान्। सहदेवः तस्य समीपस्थः निकटस्थः कथनस्य अभिप्रायः सहदेवः राज्ञा युधिष्ठिरेण सह एव सर्वदा भविष्यति इति युधिष्ठिरस्य भावः। युधिष्ठिरः अग्रे पुनः स्वज्येष्ठान् प्रति श्रद्धा सुमनानि अर्पयति। अत्र श्राद्धस्य वर्णनम् आयति। ततो युधिष्ठिरो राजा ज्ञातीनां ये हता मृधे श्राद्धानि कारयामास तेषां पृथक् उदारधीः। सः राजा युधिष्ठिरः ये तस्य सम्बन्धिनः भ्रातरः ज्येष्ठाः पितरः पितामहाः रणभूमौ युद्धे हताः आसन् तेषां सह सर्वेषां पृथक् पृथक् उदारचित्तेन श्राद्धकार्याणि कारयामास कृतवान्। 42 अध्याये तस्य अग्रिमे 43 च अध्याये श्रीकृष्णं प्रति धन्यवादं समर्पयति राजा युधिष्ठिरः। हे कृष्ण, तव कृपया मया एषा पृथिवी जिता अस्ति, भवते धन्यवादः इति। तव कृष्ण प्रसादेन नयेन च बलेन च पुनः प्राप्तमिदं राज्यं पितृपैतामहं मया। हे कृष्ण, हे जनार्दन, हे माधव, हे गोविंद, तव प्रसादेन बलेन अनुकंपया दयया कृपया च इदं पितृपैतामहं राज्यं मम पितॄणां पितामहानां च यद् राज्यं पूर्वम् आसीत् तद् राज्यं भवतः कृपया मया पुनः प्राप्तमस्ति, अतः अहं भवते धन्यवादान् प्रकटयामि, कार्तज्ञम् आविष्करोमि भवन्तं प्रति। बहुभिर्नामभिः तन्नमति सः कृष्णः। कृष्णस्य सहस्रनामानि सन्ति। विष्णुसहस्रनाम स्तोत्रं वयं सर्वे जानीमः एव। तत्र कृष्णस्य विष्णोः सहस्राधिकनामानि वर्तन्ते। तत्र विभिन्ननामैः सह नामभिः कृष्णस्य तत्र प्रशंसां करोति, तन्नमति। तदनन्तरं च भीष्मपितामहस्य तस्य राजधर्मविज्ञानस्य भीष्मस्य सरसय्यायाश्च वर्णनं समायाति। अत्र मध्ये कृष्णसहिताः सर्वेपि राजानः भीष्मपितामहस्य दर्शनार्थं गच्छन्ति। मार्गे च परशुरामकथां वदति कृष्णः।
कृष्णः युधिष्ठिरं कथयति यत् हे कौन्तेय, हे युधिष्ठिर, भवान् शृणु, अहं भवन्तं परशुरामस्य कथां श्रावयामि यावत् मया सा कथा श्रुता। शृणु कौन्तेय रामस्य मया यावत् परिश्रुतं। परशुराम पितुः जमदग्निमुनेः शिरः कर्तितवन्तः अर्जुनपुत्राः। अत्र अयम् अर्जुनः मन्ये कश्चित् भिन्नः अर्जुनः। तो तत्र हे कौन्तेय, ये जमदग्नेः शिरः यदा कर्तितं तदा पितृवधाम आर्दामः, ततः पितृवधार्दामः परमं मन्युमानमान् निःक्षत्रियां प्रतिश्रुत्य महीं शस्त्रमगृह्णत। सः क्षत्रियविहीनां पृथिवीं कर्तुं शस्त्रं गृहीतवान् परशुरामः बहु क्रोधेन, यतोहि तस्य पितुः हननं कृतम् आसीत् तत्र अर्जुनपुत्रैः। एतस्मात् कारणात् अग्रे पुनः कतिवारम् इति वदन्ति, त्रिसप्तकृत्वः पृथिवीं कृत्वा निःक्षत्रियां प्रभुः दक्षिणामश्वमेधान्ते कश्यपाय ददत्ततः। त्रिवारं सप्त सप्त इति योजयामः चेत् एकविंशतिः इति भवति। कथनस्य अभिप्रायः, एकविंशतिवारं पृथिवीं क्षत्रियरहितां कृतवान् परशुरामः स्वपरशुना। सः यद्यपि ब्राह्मणकुले समुत्पन्नः आसीत् तथापि अनन्तरम् अश्वमेधनामकं यज्ञम् आयोजितवान्। तत्र अश्वमेधयज्ञस्य अन्ते दक्षिणारूपेण कश्यपमुनये एतां समग्रामपि पृथिवीं सः दत्तवान् इति एषा कथा। तदा युधिष्ठिरस्य मनसि जिज्ञासा भवति यत् एषः परशुरामः एकविंशतिवारं क्षत्रियरहितां पृथिवीं किमर्थं कृतवान् इति। तो तदग्रे शरशय्यायाः वर्णनमस्ति। ततो रामस्य तत्कर्म श्रुत्वा राजा युधिष्ठिरः विस्मयं परमं गत्वा प्रत्युवाच जनार्दनं। जनार्दनं कृष्णम् उवाच पुनः, हे कृष्ण, हे जनार्दन, राजा परशुरामः किमर्थम् एवं कृतवान्, एकविंशतिवारं किमर्थं क्षत्रियरहितां पृथिवीं कृतवान् इति सः परमं विस्मयं। तो तदा यथा यान्तो तदा तातो तावच्युत युधिष्ठिरौ जगमतुर्यत्र गाङ्गेयः सरतल्पगतः प्रभु। तो एवं सः प्रश्नोत्तरं कुर्वन् कृष्णः युधिष्ठिरः भीष्मपितामहं द्रष्टुं गच्छन्ति। तो तत्र तथा यान्तौ तदा तातो तौ अच्युत युधिष्ठिरौ, कृष्ण युधिष्ठिरौ तत्र प्राप्तवन्तः यत्र गाङ्गेयः अर्थात भीष्मपितामहः शरशय्यायाम् आसीत्, तत्र ते प्राप्तवन्तः। अग्रे श्रीकृष्णः भीष्मपितामहं पृच्छति, सादरं निवेदयति च। सुसूक्ष्मोऽपि देहे वै शल्यो जनयते रुजं, किं पुनः सरसंघातैश्चित्तस्य तव भारत। हे भीष्मपितामह, सामान्यं सूक्ष्मं लघु कंटकम अपि यदि पादे देहे शरीरे कुत्रापि समायाति महान्तं महतीं पीडां जनयति। भवान् तु तत्र शरशय्यायाम् अस्ति, भवतः समग्रेपि शरीरे बाणानां तत्र भेदनं, बाणैः भेदनं जातमस्ति, भवान् बहु कष्टम् अनुभवति, कथं भवतः मनसि के विचाराः समायान्ति इति प्रश्नः। सपाण्डवे यस्य मनः समुत्थितं नरेन्द्र शोकं व्यपकर्ष मेधया, भवद्विधा ह्युत्तमबुद्धिविस्तरा विमुह्यमानस्य जनस्य शान्तये। हे भीष्म पितामह, एतस्य युधिष्ठिरस्य मनसि यत् शोकं समुत्थितम् अस्ति तत् शोकं भवान् स्वबुद्ध्या स्वमेधया व्यपकर्ष अपाकुरु इति निवेदयति। भवद्विधा उत्तम बुद्धिविस्तराः, भवद्विधा धर्मवन्तः ज्ञानवन्तः जनाः जनस्य शान्तये एतादृश विमुह्यमानस्य यः शोकाकुलः जनः अस्ति तस्य शोकाकुलस्य युधिष्ठिरस्य शान्तये भवादृशाः एव उपयुक्ताः भवन्ति इति श्रीकृष्णस्य निवेदनं। तस्य निवेदनम् अङ्गीकृत्य भीष्मस्य उपदेशस्य आरम्भः भवति। सः वदति, श्रुत्वा तु वचनं भीष्मो वासुदेवस्य धीमतः
किंचिदुन्नाम्य वदनं प्राञ्जलिर्वाक्यमब्रवीत्। भीष्म पितामहः श्रीकृष्णस्य एतद् वचनं श्रुत्वा किंचित् शिरः उन्नाम्य उपरि उत्थातुं प्रयत्नं विधाय वदनं स्वकीयं मुखम् अग्रे कृत्वा प्राञ्जलिः हस्तौ संयोज्य वदति। बहुभिर्नामभिः पूर्वं सः कृष्णं नमति, तदनन्तरं च प्रवदति, हे कृष्ण, हे वासुदेव, हे जनार्दन, कृष्णाय नमः, जनार्दनाय नमः, सच्चिदानंद रूपाय विश्वोत्पत्त्यादि हेतवे तापत्रय विनाशाय श्री कृष्णाय वयं नुमः। एवं प्रकार विविध नाम भी कृष्णस्य अभिवादनं करोति। किं चाहमभिधास्यामि वाक्पते तव सन्निधौ यदा वचो गतं सर्वं तव वाचि समाहितं। हे प्रभो, अहं किं वक्तुं शक्नोमि? भवान् वाक्पतिः अस्ति, तव सन्निधौ मम का गतिः? अहं यत्किमपि चिन्तयामि तत्सर्वमपि तव वाचि समाहितं वर्तते। भवान् सर्वं जानाति, किमर्थं माम् उपदेष्टुं मां वदति? प्रब्रूयान्मद्विधः कश्चित् गुरौ शिष्य इव स्थिते। सः भीष्मपितामहः श्रीकृष्णं गुरुः, यतोहि श्रीकृष्णः जगद्गुरुः। सः वदति, गुरौ अत्र सम्मुखे स्थिते मादृशः अकिञ्चनः शिष्यः किं वक्तुं शक्नोति? किं वा तस्य वक्तुं धैर्यं स्यात्? अथ एवं प्रकारेण ते ततः निर्गच्छन्ति राजधानीं प्रति। श्रीकृष्णः तेन सह युधिष्ठिरश्च पुनः हस्तिनापुरं प्रति समायान्ति। एवं क्रमेण अत्र अग्रे पुनः भीष्मस्य उपदेशः। श्रीकृष्णः युधिष्ठिरादयः पाण्डवाः भीष्मं राजधर्मं पृच्छन्ति। तदा भीष्मः वदति, सत्यनित्यः क्षमा नित्यो ज्ञाननित्यो तिथिप्रियः यो ददाति सतां नित्यं समां पृच्छतु पाण्डवः। भीष्म पितामहः वदति, कः मां प्रष्टुं शक्नोति? यः सत्यनित्यः स्यात्, नित्यं सत्यं वदति, क्षमाशीलः यः स्यात्, अनन्तरं ज्ञाननित्यः यः ज्ञानी अस्ति, अथ च अतिथिप्रियः अतिथीनां यः सेवां करोति सः, यः सदा दानं यो ददाति सतां नित्यं, सज्जनेभ्यः नित्यं दानं ददाति यः सः तादृशः पाण्डवः मां पृच्छतु। तस्य प्रश्नकरणे कोऽपि क्लेशः नास्ति इति। वासुदेव उवाच, लज्जया परयोपेतो धर्मात्मा स युधिष्ठिरः अभिशाप भयात् भीतो भवन्तं नोपसर्पति। हे भगवान, हे भीष्म पितामह, भवान् ज्येष्ठः श्रेष्ठः अस्ति। एषः लज्जावशात् संकोचवशात् युधिष्ठिरः धर्मात्मा युधिष्ठिरः भवन्तं न उपसर्पति। कारणम् एषः युद्धे भवन्तं तत्र सरसय्यायां दृष्ट्वा आत्मानं बहु शोकाकुलं लज्जायुक्तं मन्यते। अतः कदाचित् भवान् अभिशापं न दद्यात्। एतस्मात् अभिशाप भयात् भीतः सन् एषः भवतः पार्श्वे नागच्छति इति कथनस्य अभिप्रायः। पुनः भीष्म उवाच, इदानीं भीष्म पितामहः किं कथयति? ब्राह्मणानां यथा धर्मो दानम् अध्ययनं तपः क्षत्रियाणां तथा कृष्ण समरे देहपातनं। द्वितीय भागे भी यथा तत्र वर्णितम् आसीत् यद् क्षत्रियाणां वीरगति प्रापणं, क्षत्रियाणां तत्र समरे मृत्युः उत्तमा एव, उत्तमः। ब्राह्मणानां यथा धर्मो दानम् अध्ययनं तपः, दानम् अध्ययनं तपः ब्राह्मणानां यथा धर्मः वर्णितः अस्ति तथैव क्षत्रियाणां रणभूमौ देहपातनं शरीरत्यागः प्रशस्तमेव, प्रशस्तः। पृच्छ मां तात विश्रब्धं मा भयस्त्वं कदाचन। हे युधिष्ठिर, भवान् मां पृच्छतु, भयं विना पृच्छतु इति भीष्म पितामहः वारं वारं तं वदति। ततः युधिष्ठिरः भीष्म पितामहं राजधर्म विषये प्रश्नं पृच्छति। कः सः प्रश्नः? राजधर्मान् विशेषेण कथयस्व पितामह। हे पितामह, अन्यान् धर्मान् अपि कथय, किन्तु राजधर्मान् विशेषेण कथय। कारणम् अहं राजा, मया प्रजायाः पालनं करणीयं, तर्हि अहं कथं प्रजायाः पालनं करिष्यामि तद्विषये राजधर्मान् भवान् माम् उपदिश इति भीष्म पितामहः वदति। अथ राजधर्मवर्णनं। भीष्मः वदति, नमो धर्माय महते नमः कृष्णाय वेधसे ब्राह्मणेभ्यो नमस्कृत्य धर्मान् वक्ष्यामि शाश्वतान्।
पूर्वं धर्माय महते महते धर्माय नमः। यतो हि धर्मः एव महान्, वेदोऽखिलो धर्ममूलं, धर्मो रक्षति रक्षितः। विभिन्न प्रकारक तत्र धर्म विषये सूक्तयः विलसन्ति संस्कृतवाङ्मये यत्र तत्र सर्वत्र। अपुनः कृष्णं नमति, नमः कृष्णाय वेधसे। यः ज्ञाता अस्ति, सर्वं जानाति, सच्चिदानन्दरूपः कृष्णः, तमपि नमति। ब्राह्मणेभ्यो नमस्कृत्य ब्राह्मणान् नत्वा वदति भीष्मपितामहः, शाश्वतान् धर्मान् वक्ष्यामि, शाश्वत ये धर्माः सन्ति तान् वदामि। एवं भीष्मः राजधर्मान् उपदिशति। भाग्य पुरुषार्थयोः तत्र मध्ये चर्चां करोति कि भाग्य पुरुषार्थयोः कः श्रेष्ठः कश्च ज्येष्ठः। साधारणं द्वयं हेतत् दैवमुत्थानमेव च, पौरुषं हि परं मन्ये दैवं निश्चित्य मुच्यते। अत्र वदति भाग्यं पुरुषार्थश्च उभयम् अपि द्वयमपि साधारणं सामान्यं, किन्तु पौरुषं हि परं मन्ये, पुरुषार्थं किंचित् उत्तमम् अहं चिन्तयामि। कारणं दैवं निश्चितमुच्यते, दैवं तु निश्चितमस्ति। यद् पूर्वं विधिना ललाट लिखितं तन्मार्जितुं कः क्षमः। तत्र भगवता भर्तृहरिणा स्वकीये नीतिशतक नामके ग्रंथे उक्तं यत् पूर्वं विधिना ललाट लिखितं तन्मार्जितुं कः क्षमः। अर्थात यद् अस्माकं भाग्ये लिखितम् अस्ति तस्य परिमार्जनं कोऽपि कर्तुं न शक्नोति। यद् भविष्यति तद् भविष्यति। किन्तु पौरुषं पौरुषं यद् भवान् कर्तुं शक्नोति, समग्रा पृथिवी भवतः सम्मुखे अस्ति, अत्र अनेकविध पदार्थाः सन्ति, भवान् तेषां सर्वेषाम् उपभोक्ता अस्ति, उपभोगं कर्तुं शक्नोति, किन्तु तत्र पुरुषार्थः प्रदर्शनीयः, यत्नः करणीयः। यत्ने कृतेपि न हि सिद्ध्यति कोऽत्र दोषः, एवम् एषापि सूक्तिः। यदि प्रयत्ने कृते न सिद्ध्यते तत्र दोषः नास्ति, किन्तु कार्यं करणीयम्। अत्र भीष्मपितामहः अपि युधिष्ठिरं वदति पौरुषम् उत्तमम् अस्ति भाग्यात्, न हि सत्यात् ऋते किंचित्। इयं सूक्तिः अपि तत्र महाभारतस्य शान्तिपर्वणः विशिष्टा सूक्तिः। यथा सन्तोषः परमं सुखम् इति पूर्वम् आगतमासीत् द्वितीये भागे, इदानीं तृतीये भागे न हि सत्यात् ऋते किंचित्। सत्यात् ऋते किंचिदपि जगति शाश्वतं नास्ति, सत्यम् एव शाश्वतं धर्मः इति अत्र भीष्मपितामहस्य उपदेशः। राजधर्म वर्णन विषये राजा कथं भवेत्, कीदृशकार्याणि कुर्यात्, प्रजानां जनतानां पालनं कथं कुर्यात्। मृदु हि राजा सततं लङ्घ्यो भवति सर्वशः, तीक्ष्णाच्चोद्विजते लोकः तस्मादुभयमाचर। कथयन्ति यः राजा मृदुः, यस्य स्वभावः मृदु स्वभावः अस्ति, तस्य नियमानाम् उल्लङ्घनं भवति सर्वदा जनैः क्रियते। यदि राजा बहु तीक्ष्णः अस्ति तर्हि तस्मादपि लोकः उद्विजते, अर्थात अतः उभयम् आचरणीयं राज्ञा। कदाचित् मृदुः स्यात्, कदाचित् तीक्ष्णः स्यात्, न केवलं मृदुः न केवलं तीक्ष्णः। अतः वदति अग्रे तस्मात् नित्यं दया कार्या चातुर्वर्णे विपश्चिता, अधर्मात्मा सत्यवाक् चैव राजा रञ्जयति प्रजाः। नित्यं चातुर्वर्णे विपश्चिता विदुषा राज्ञा दया करणीया। ब्राह्मण क्षत्रिय वैश्य शूद्रादीनां सर्वेषाम् उपरि दयाभावः करुणाभावः स्थापनीयः। धर्मात्मा स्यात् राजा, सत्यवाक् चैव। यः राजा सत्यवादी अस्ति, धर्मात्मा अस्ति, धार्मिक कार्याणि करोति, सः राजा एव प्रजानां मनः रञ्जयति, मनोरञ्जनं करोति। अस्मिन् भागे अस्माभिः राज्ञः कर्तव्यविषये पठितम्, अथ च उत्तम राजानः के सन्ति तद्विषयेपि अधिगतम्। अग्रिम भागे वयं राज्ञैः कथं वर्तितव्यम् इत्यस्मिन् विषये ज्ञास्यामः। तत् तावत् भवतु तावत् शुभं।